ॐ सिद्धकुञ्जिकास्तोत्रम्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेन चण्डी जापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं न विधानं च न न्यासो न च वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानापि च दुर्लभम्। गोपनीयप्रयत्नेन स्वयो नीरवपार्वती। मारणं मोहनं वंशं स्तम्भनो चाट्टनादिकं पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्र। ॐ ऐं ह्रीं क्लीं चामुण्डाय विश्चे। ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ॐ ऐं ह्रीं क्लीं चामुण्डाय विश्चे ज्वलहं सं लं क्षं फट् स्वाहा इति मन्त्र। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमार्दिनि नमः कैटभारिण्ये नमस्ते महिषार्दिनि नमस्ते शुभयित्रै च निशुम्भासुरघातिनि। जाग्रत हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च ऐकारी वरदायिनी विच्चे चाभयता नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं ध्रुजटे पत्नी वां वीं वुं वागिरीश्वरी क्रां क्रीं कुं कालिका देवी शां शीं शुं मे शुभं गुरु। हुं हुं हुंकाररूपिण्ये जं जं जमदग्नि भ्रां भ्रीं भ्रूं भैरवी भद्रे भैवान्येते नमो नमः। अं कं चं टं तं पं यं शं बिन्दु ऐं विं हं क्षं धिजाग्र धिजाग्र त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा शां सीं सुं सप्तसती दैव्या मन्त्रसिद्धं करुषु मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागीर्ति हेतवे अभक्तेन विदातव्य गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीना शक्तशती पठेत् न तस्य जायते सिद्धिररण्ये रोदन यथा। इति श्रीरुद्रयामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिकास्तोत्रं सम्पूर्णम्। ॐ तत्सत्।